शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम्। हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम्। हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम्। हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम्। हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम्। हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम्। हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम्। हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम्। हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम्। हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम्। हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम्। हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम्। हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम्। हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम्। हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम्। हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम्। हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम्। हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम्। हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया
तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम्
हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे
यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया
तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम्
हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् हे गौरी शङ्करार्धाङ्गे यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणी कान्ताकान्तं सुदुर्लभम् ఇలాంటి మరిన్ని భక్తి గీతాల కోసం మా ఛానల్ను సబ్స్క్రైబ్ చేసి ఈ వీడియోను షేర్ చేయండి.